ह्रीं ह्रौः मेतलम्। ॐ ह्रीं श्रीं पादौ सौः पायत् ह्रीं श्रीं क्लीं कुत्सिता मम। ॐ ह्रीं श्रीं कुटिला ह्रीं क्लीं पादवृष्टं च मे आवतु। ॐ श्रीं ह्रीं श्रीं च मे पातु पादस्था अङ्गुलीः सदा। ॐ ह्रीं सौः ऐं कुहुः मज्जाम्। ॐ श्रीं कुन्ती मम आवतु। रक्तं कुम्भेश्वरी ऐं क्लीं शुक्लं पायाच्छकूचरी पातु मे अंगानि सर्वाणि। ॐ ह्रीं श्रीं क्लीं ऐं सौः सदा। पादादिमूर्धपर्यन्तं ह्रीं क्लीं श्रीं कारुणी सदा। मूर्धादिपादपर्यन्तं पातु क्लीं श्रीं कृतिर्मम। ऊर्ध्वं मे पातु भ्रां ब्रां हीं अधः श्रीं शाम्भवीं मम। दुं दुर्गा पातु मे पूर्वे वां वाराही शिवालये। ह्रीं क्लीं हूं श्रीं च मां पातु उत्तरे कुलकामिनी। नारसिंही सौः ऐं ह्रीं क्लीं